पञ्चमी दण्डनाथा च सङ्केता समयेश्वरी तथा समयसङ्केता वाराही पौत्रिणी शिवा वार्ताळी च महासेना आज्ञा चक्रेश्वरी तथा अरिग्नी चेति सम्प्रोक्तं नामद्वातशकं मुने ये नमः श्रीदण्डनाथायै नमः श्रीसङ्केतायै नमः श्रीसमयेश्वर्यै नमः श्रीसमयसङ्केतायै नमः श्रीबाराह्यै नमः श्रीपौत्रिण्यै नमः श्रीशिवायै नमः श्रीवार्ताह्यै नमः श्रीमहासेनायै नमः श्री आज्ञाचक्रेश्वर्यै नमः श्री अरिज्ञै नमः इति श्रीपाराही द्वादशनामस्तोत्रं सम्पूर्णम्